नमस्कार मित्राणि शुभसन्ध्या। OSSTT 20-21 ये विद्यार्थिनः सन्ति तेषां कृते अद्यतनसत्रं बहु गुरुत्वपूर्णं भवति। सत्रेऽस्मिन् वयं चर्चां कुर्मः संस्कृतभाषायाः महत्त्वविषये। ये केऽपि संस्कृतविद्यार्थिनः सन्ति ते तु सामान्यरूपेण संस्कृतभाषायाः महत्त्वविषये तु जानन्ति एव, तथापि एकवारं वयं परीक्षादृष्ट्या ये केऽपि विषयाः अत्यन्तं महत्त्वपूर्णाः सन्ति तेषु विषयेषु वयं सामान्यरूपेण सिंहावलोकनं कृत्वा अद्यतनसत्रम् अपि वयम् अग्रे सारयामः। तर्हि मित्राणि प्रारम्भं कुर्मः, जानीमः संस्कृतभाषायाः महत्त्वं किमस्ति इति। यदि भवन्तः OSSTT निमित्तं सिद्धतां कुर्वन्ति तर्हि भवन्तः अस्माकं यूट्यूब् चैनल् तः प्रतिदिनं सायङ्काले द्रष्टुम् अर्हन्ति। इतः भवन्तः संस्कृतविषयान् पठितुम् अर्हन्ति, पुनश्च ओडियाभाषाम् अपि। तर्हि यदि पश्यामः वयं OSSTT मध्ये भागद्वयं भवति संस्कृतविषये, ग्रूप् 1 ग्रूप् 2। ग्रूप् 1 मध्ये प्रथम अन्विति मध्ये प्रथमविषयः भवति संस्कृतशिक्षणम् इति। तत्र संस्कृतशिक्षणे पश्यन्तु, प्रथमः अन्वितेः प्रथमभागः भवति संस्कृतशिक्षणस्य सामान्य उद्देश्यं महत्त्वं च। द्वितीय अस्ति माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं, संस्कृतशिक्षायाः सुगमकौशलं, श्रवणं वाचनं पठनं लेखनं। प्रायतः एतस्मात् सन्दर्भात् अङ्कद्वयं निश्चयेन एव आगच्छति। संस्कृतभाषायाः उद्देश्य महत्त्वसन्दर्भात् प्रायतः उद्देश्य अपेक्षया महत्त्वसन्दर्भात् प्रश्नद्वयं तु निश्चयेन भवति। अतः वयम् एतस्मिन् सन्दर्भे चर्चाम् इदानीम् आरम्भं कुर्मः। प्रारम्भिकसमये पश्यामः भाषा का अस्ति, भाषा भवति, अनन्तरं संस्कृतभाषा आगच्छति, तदनु संस्कृतभाषायाः महत्त्वम् आगच्छति। अतः प्रारम्भिकसमये भाषासन्दर्भे सामान्यरूपेण चर्चां कुर्मः। भाषाशब्दः संस्कृतभाषायाः भाष् धातुतः निष्पन्नः। जानीमः वयं यत् अस्माकं भाषाशब्दः अस्ति, भाषाशब्दः संस्कृतभाषायाः भाष् धातुतः निष्पन्नः भवति। पुनश्च भाषा अस्माकं भाव अभिव्यक्तेः मुख्यसाधनं भवति। अस्माकं मनसि यत् चिन्तनम् अस्ति तद् अभिव्यक्ति अर्थात् प्रकाशनाय सरलः मार्गः अथवा सरलं साधनं भवति भाषा। अहं यत् किमपि चिन्तयामि तद् सर्वम् अहं यदि अत्र अभिव्यक्ति अर्थात् प्रकाशनं करोमि चेत् तस्य माध्यमः कः भवति, भाषा एव भवति। भाषाद्वारा एव अहं मम मनसि यत् किमपि आगच्छति तत्सर्वम् अत्र अहम् उपस्थापयामि। अतः भावानाम् अभिव्यक्तिः अपि मुख्यसाधनम् अस्माकं भाषा भवति। परवर्ती बिन्दुः अस्ति जनानां मुखतालु आदिभ्यः उच्चारण अवयभ्यः समुच्चारितानां सार्थक ध्वनिसमुदायानां समष्टि एव भाषा भवति। अन्य एकः बिन्दुः अस्ति, यत्र किम् अस्ति, मुख तालु आदि पुनश्च उच्चारणाय ये केऽपि अस्माकं शरीरस्य अङ्गाः वर्तन्ते, यथा जिह्वा भवतु, तालु भवतु, नासिका भवतु, ओष्ठो भवतु, कण्ठः भवतु, एतेषां सम्मिश्रणेन यद् मुखात् अस्माकं बहिरागच्छति तदेव भाषा इति उच्यते। भाषाद्वारा व्यक्तित्वविकासं भवति, पुनश्च भाषाद्वारा एव वयं समाजे स्वतन्त्रपरिचयम् अपि प्राप्नुमः। अन्ते अस्ति भाषा एव अस्माकं सामाजिकसंस्कृतेः परिचयम् अपि ददाति। पश्यन्तु व्यक्तित्वविकासं भाषाद्वारा कथं भवति। उदाहरणरूपेण भवन्तः भाषा अस्माकं भारतस्य प्रधानमन्त्रीं वयं द्रष्टुं पारयामः। सः यत्र कुत्रापि गच्छन्ति, यस्मिन् प्रदेशं प्रति गच्छन्ति तत्र सः तां भाषामेव वदन्ति। यथा उत्कलप्रदेशं प्रति आगच्छन्ति चेत् तत्र वाक्यद्वयम् ओडियाभाषया वदन्ति। यदि आन्ध्रप्रदेशं प्रति गच्छन्ति तत्र वाक्यद्वयं तेलुगुभाषायां वदन्ति। अनेन किं भवति, तत्रत्य ये जनाः सन्ति ते तस्मै स्नियन्ति एव। अर्थात् यदि वयं पश्यामः जनद्वयस्य भाषणं, सामान्यरूपेण प्रधानमन्त्रीमहोदयस्य भाषणं पश्यन्तु, तस्य भाषा कीदृशी अस्ति। द्वितीये वयं द्रष्टुं पारयामः काङ्ग्रेस् अध्यक्ष राहुल् गान्धी महोदयं, तस्य भाषाशैली कीदृशी अस्ति। अनेन वयं ज्ञातुं पारयामः व्यक्तित्वस्य विकासः कथं भवति। ये केऽपि सामान्यजनाः भवन्ति, पुनश्च ये केऽपि विशिष्टाः जनाः सन्ति, ते अपि सर्वदा सर्वे भाषाद्वारा एव स्वस्य व्यक्तित्वस्य विकासमेव कुर्वन्ति। परवर्ती विषये पश्यामः, समाजे स्वतन्त्रपरिचयं वयं प्राप्नुमः। यदा अस्माकं भाषा सम्यक् भवति, कदाचित् वयं सामान्यरूपेण केरलं प्रति गच्छामः
तत्रस्य या भाषा अस्ति मलयाळं भाषा यदि वयं जानीमः तत्रस्थ ये जनाः सन्ति तत्रापि अस्माकं स्वतन्त्रपरिचयः अपि निर्माणं भवति तेषां समीपे। अतः स्वतन्त्रभाषाद्वारा अपि वयं स्वतन्त्रपरिचयमपि प्राप्नुमः। संस्कृतेः अपि परिचयं ददाति भाषा। भाषाद्वारा अस्माकं यत् किं भवति समाजे अस्माकं भवति तत्रापि वयम् एकं परिचयमपि समाजे अस्माकं संस्कृतेः कृते अपि एकं स्वतन्त्रपरिचयमपि दातुं शक्नुमः। परवर्ती केचन परिभाषाः सन्ति, काचन परिभाषाः तेषां विषये सामान्यरूपेण चर्चां कुर्मः। भाषासन्दर्भे स्वीट् महोदय वदति ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणम् एव भाषा। स्वीट् महोदयस्य उक्तिः एषा अस्ति, ध्वन्यात्मकशब्दैः अर्थात् ध्वनिद्वारा ये शब्दाः आगच्छन्ति, पुनश्च ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणं, ध्वनियुक्तशब्दैः विचाराणां प्रकटीकरणम्, अस्माकं मनसि यद् किमपि विचारः आगच्छति तदेव परिप्रकाशनम् एव भाषा इति उच्यते। प्रथमांशः अस्ति एव ध्वन्यात्मकशब्दे विचाराणां प्रकटीकरणम् एव भाषा। द्वितीयः अस्ति प्लाटो महोदयस्य उक्तिः अस्ति, चिन्ता आत्मनः निरववार्तालापः, किन्तु यदा तदेव मुखे आयाति तदा सा भाषा भवति। अर्थात् वयं मनसि यत्किमपि चिन्तयामः तद् सर्वं किं भवति, निरववार्तालापः भवति। केन सह, आत्मनः सह एव अस्माकं निरववार्तालापः भवति। यत् चिन्तयामः तत्तु न वदामः, यदा वयं चिन्तयामः तदा आत्मनः निरववार्तालापः भवति, किन्तु तदेव यदा मुखे आगच्छति तदा सा किं भवति, भाषा भवति। परवर्ती विषय अस्ति दण्डी महोदयस्य उक्तिः अस्ति, वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। एतदुक्तिः केन उक्तम् इत्युक्ते दण्डी महोदय वदति, वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। अत्यन्तं महत्त्वपूर्ण उक्तिः अस्ति। कदाचित् परीक्षायामपि एतादृशी उक्तयः अपि भवितुम् अर्हन्ति, अतः एतत् सर्वं भवन्तः स्वटिप्पणीपुस्तिकासु अपि लेखितुम् अर्हन्ति। इदानीं संस्कृतभाषाविषये सामान्यरूपेण पश्यामः। संस्कृतं भारतस्य जगतः वा भाषासु एकतमा प्राचीनतमा भाषा वर्तते। जानीमः वयमेव अस्माकं भारतस्य सर्वप्राचीनतमा भाषा अथवा भारतीयभाषाणां जननी इति वयं वदामः। भारती, सुरभारती, अमरभारती, अमरवाणी, सुरवाणी, गिर्वाणवाणी, गिर्वाणी, देववाणी, देवभाषा, संस्कृतवाक्, दैवीवाक् इत्यादिभिः नामभिः एषा प्रसिद्धा। संस्कृतभाषायाः एताः प्रतिशब्दाः अथवा पर्यायवाची शब्दः इति अपि वयं वक्तुं शक्नुमः एव। संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः इति कवे दण्डिनः बहु प्रसिद्धा उक्तिः अस्ति। संस्कृतभाषा सन्दर्भे नैकाः उक्तयः वर्तन्ते, किन्तु तेषु आचार्य दण्डिनः कश्चन प्रसिद्धा उक्तिः वर्तते, संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः इति तस्य उक्तिः अस्ति। अग्रे पश्यामः वयं संस्कृतभाषायाः महत्त्वसन्दर्भे पश्यामः। संस्कृतभाषा भारतीयभाषाणां जननी अस्ति, नास्ति अत्र काचित् संशयः अपि। अस्माकं या कापि भारतीयभाषां भवन्तः पश्यन्तु, तत्र प्रायः एव संस्कृतशब्दानाम् एव प्रयोगः भवति। यस्मात् कारणात् वयं वक्तुं शक्नुमः यत् संस्कृतं भारतीयभाषाणां जननी इति। इतोपि संस्कृतं भारतीयभाषा इत्युक्ते आर्यभाषा पुनश्च द्राविडभाषा, तत्रापि विभक्तद्वयं भवति। संस्कृतं भवति आर्यभाषाणां जननी, द्राविडभाषाणां पोषणी इति। एतदपि अस्माकं किञ्चित् मनसि स्थापनीयं यत् द्राविडभाषा इत्युक्ते तेलुगु, तमिळ्, पुनश्च मलयाळम् एतासां भाषाणां संस्कृतं पोषणी भवति, न तु जननी भवति। जननी केषां भवति, आर्यभाषाणाम्, अर्थात् उत्कलभाषा भवतु, ओडिया भाषा भवतु अथवा बङ्गालीभाषा भवतु इत्यादीनां भाषाणां संस्कृतं जननी भवति, किन्तु द्राविडभाषाणां पोषणी भवति। द्वितीयः अस्ति यत् अस्माकं वेदाः, पुराणानि, धर्मशास्त्रादिग्रन्थाः अपि अस्माकं संस्कृते एव सन्ति। यत् सर्वम् अस्माकं भारतीयसंस्कृतेः परिचयं धारयति। भारतीयसंस्कृतेः परिचयं कः धारयति इत्युक्ते वेदाः धारयन्ति, 18 पुराणानि धारयन्ति, धर्मशास्त्रादिग्रन्थाः धारयन्ति। अतः एते सर्वे एव अस्माकं भारतीयसंस्कृतेः परिचयं धारयन्ति। ते सर्वे अपि संस्कृतभाषया एव लिखिताः सन्ति। परवर्ती विषयं प्रति गच्छामः। संस्कृतस्य भाषासाहित्यं व्याकरणादिषु समृद्धं वर्तते। व्याकरणविषये तु चर्चां न कुर्मः। पाणिनेः रचिताः अष्टाध्यायीग्रन्थः विश्वस्य सर्वोत्तमव्याकरणग्रन्थः इति सर्वैः स्वीकृतः।
पुनश्च संस्कृतसाहित्यविषये अपि वा किं वा वदामः वयम् अभिज्ञानशाकुन्तलं नाटकं भवतु अथवा मेघदूतं भवतु, एते सर्वे अपि विषयाः अन्येषु भाषासु अपि विरचिताः सन्ति, अन्येषु भाषासु अपि अनुवादितम् अस्ति एव। अतः संस्कृतभाषायाः व्याकरणसाहित्यमपि सुसमृद्धं वर्तते, अतः एतदपि अस्माकं संस्कृतभाषायाः कश्चन महत्त्वं भवति। पुनश्च बौद्धिक आध्यात्मिकज्ञानादि अपि अत्र निहितं भवति, अर्थात् यत् जनानां कृते इदानीन्तन जनानां कृते बौद्धिकम् अत्यन्तम् आवश्यकं भवति, बौद्धिकद्वारा एव तेषां विकासः भवति। अतः बौद्धिकतत्त्वाः सन्ति, अत्र आध्यात्मिकतत्त्वाः सन्ति, अर्थात् पुरातनकाले यदि वयं पश्यामः, जनाः शिक्षाग्रहणं किमर्थं कुर्वन्तः आसन्, अर्थात् धर्म अर्थ काम मोक्षात्मक पुरुषार्थचतुष्टयं प्राप्तिनिमित्तमेव तेषां पठनमेव चलनासीत्। पुनश्च अस्माकं भारतीयसंस्कृति अपि संस्कृते एव निहितमस्ति। वयं द्रष्टुं पारयामः, या कापि यज्ञः भवतु, कर्मकाण्डः भवतु, अथवा यत्किमपि पूजादिकर्म भवतु, सर्वमेव अस्माकं संस्कृतभाषया एव भवति। अतः वयं वक्तुं निश्चयेन पारयामः यत् संस्कृते एव भारतीयसंस्कृतिः निहितम् अस्ति इति। परवर्ती समये केचन इतोपि महत्त्वपूर्ण अंशान् वयं पश्यामः। चरित्रनिर्माणाय अपि संस्कृतभाषा अत्यन्तं महत्त्वपूर्णं भवति, यतोहि चरित्रनिर्माणाय कश्चन अत्यन्तं प्रसिद्धं सुभाषितं वर्तते, मातृवत् परदारेषु परद्रव्येषु लोष्ठवत्। सुभाषितम् एतद् चाणक्येन एव उक्तम्। अनेन सुभाषितेन एव वयं द्रष्टुं पारयामः भारतीय सांस्कृतिकपरम्परा कियत् पर्यन्तं समृद्धम् आसीत्। उत्तमचरित्रनिर्माणाय अस्माकं चिन्तनं कथं भवेत्, तदर्थमपि एतादृशः उपदेशाः अपि अत्र निहिताः सन्ति। वैज्ञानिकीभाषारूपेण अपि सङ्गणकाय उपयुक्ता भाषा इति व्रिक्स् महोदयः एव उक्तवान् एव। पुनश्च संस्कृतं सङ्गणकाय उत्तमभाषा, पुनश्च एषा वैज्ञानिकीभाषा इति व्रिक्स् महोदयः एव वदति। पुनश्च माक्समुलर् महोदयेन 1857 वर्षे ख्रीष्टाब्दे ऋग्वेदस्य अनुवादं कृतवान्। ऋग्वेदस्य महत्त्वं दृष्ट्वा ऋग्वेदस्य अनुवादं सः करोति। पुनश्च कश्चन पाश्चात्यः प्रसिद्धः जनः वदति, विल्सन् महोदयः, भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिः तथा। पुनश्च श्रीमद्भगवद्गीतायाः आङ्ग्लानुवादः 1785 तमे वर्षे चार्ल्स विल्किन्स् महोदयः एव अनुवादं करोति श्रीमद्भगवद्गीतायाः। तदनु वयं द्रष्टुं पारयामः, मनुः एकः वचनः अपि प्रसिद्धः वर्तते, एतद्देश प्रसूतस्य सकाशत् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्यां सर्वमानवः। मनुः वदति, एतस्मात् प्रदेशात् एतस्मात् देशात् बहवः मानवाः शिक्षां गृहीत्वा स्वस्वचरित्रं स्वस्वपरिचयं विश्वे सर्वत्र सर्वे संस्थापितवन्तः इति। पुनश्च यदा कश्चन अमेरिका देशं प्रति गत्वा तत्र लण्डन् मध्ये कश्चन सेण्ट् जेसिफ् विद्यालये प्राथमिककक्षा मध्ये दृष्टवान्, संस्कृतं ते निबन्धरूपेण पाठयन्ति। तत्र स पृष्टवान्, पाठनस्य कः लाभः अस्ति? तदा ते वदन्ति, संस्कृतपाठनेन अस्माकम् अत्र बौद्धिकविकासः भवति, अतः वयं छात्रान् संस्कृतं प्राथमिककक्षातः पाठयामः इति। अतः एते केचन अत्यन्तं महत्त्वपूर्णविषयाः आसन्, महत्त्वः आसन्। इतोपि वयं द्रष्टुं पारयामः, संस्कृतं प्राचीनतमा भाषा अस्ति, जानीमः वयं, यतोहि वेदाः उपनिषदाः सर्वे ग्रन्थाः अपि संस्कृतभाषायां विरचिताः सन्ति। पुनश्च संस्कृतम् अन्यभाषाणां जननी वर्तते, अतः वयं निश्चयेन वक्तुं शक्नुमः संस्कृतं प्राचीनतमा भाषा इति। सांस्कृतिकी भाषा अपि संस्कृतं वर्तते, यतोहि अत्र उदारचरितानां तु वसुधैव कुटुम्बकम् एतादृशाः चिन्तनानि सन्ति, सर्वे भवन्तु सुखिनः, एतादृशानि महत्त्वपूर्णानि अंशाः सन्ति। यतः सांस्कृतिकी भाषा इति अपि वयं वक्तुं शक्नुमः। राष्ट्रीय एकतायाः भाषा अपि संस्कृतं भवति। यदि वयम् एकात्मतास्तोत्रं पश्यामः, तत्र उल्लिखितः अस्ति, सम्पूर्णराष्ट्रं तत्र संस्कृतभाषया वर्णितः अस्ति। अयोध्या मथुरा माया, काशी काञ्ची अवन्तिका, वैशाली द्वारिका धेया, पूरी तक्षशिला गया। तक्षस्थाने काशः भवत एव। प्रयाग पाटलीपुत्रं विजयानगरं महत्, इन्द्रप्रस्थं सोमनाथं तथा अमृतसरप्रियं। द्रष्टुं भवन्तः पारयन्ति, अयोध्या उत्तरप्रदेशस्य स्थानं भवति, तथैव मथुरा गया
अयोध्या मथुरा गया माया काशी कांची प्रत्येकं स्थानं संस्कृतं स्वस्य संस्कृतस्य महत्त्वम् अस्ति। भवन्तः अयोध्यां प्रति गच्छ, तत्र श्रीरामजन्मभूमिः वर्तते, तथैव मथुरा मध्ये श्रीकृष्णस्य जन्मस्थानं भवति। अतः प्रत्येकं स्थाने संस्कृतस्य महत्त्वम् अस्ति। अतः सम्पूर्णराष्ट्रं सः एकस्मिन् सूत्रे एव बन्धनं कृत्वा संस्कृतभाषा स्थापयति। अतः वक्तुं शक्नुमः राष्ट्रीय एकतायाः रूपेण संस्कृतभाषा अपि स्वस्य स्थानं स्वीकरोति इति। पूर्वमपि संस्कृतम् अस्माकं लोकभाषा आसीत्, तदापि जनाः संस्कृतेन अपि वार्तालापः कुर्वन्तः अपि आसन्। इदानीं केचन प्रश्नानां विषये चर्चां कुर्मः। प्रथमप्रश्नः अस्ति, मनोवचनम् आसीत् एतद्देशः प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरं पृथिव्यां सर्वमानवः। अनेन संस्कृतं कीदृशी भाषा इति वयं जानीमः। अत्यंत महत्वपूर्ण प्रश्न अस्ति। मनुः एव वचनमस्ति। किं मनुः वदति, एतत् देशात् प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्याः सर्वमानवः। अनेन वयं किं संस्कृतं कीदृशी भाषा इति वदामः। प्राचीनतमभाषा, सांस्कृतिकी भाषा, राष्ट्रीय एकतायाः भाषा, किमपि न। ये केपि उत्तरं जानन्ति ते वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति संस्कृतं राष्ट्रीय एकतायाः भाषा इति। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः इति कस्य बहुप्रसिद्धा उक्ति। अर्थात् एतद् उक्ति कस्य वर्तते। चत्वारविकल्पाः सन्ति। आचार्य दण्डी, प्लाटो, चम्स्की, अन्ये अन्ते अस्ति स्वीटी इति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः एतदुक्तिः भवति आचार्यदण्डिनः एव। आचार्यदण्डी स्वस्य काव्यप्रकाशे एतस्मिन् विषये एव लिखति। अग्रे गच्छामः। निम्नोक्तेषु का उक्ति चरित्रनिर्माणाय सहायिका भवति। चरित्रनिर्माणाय सहायिका का भवति। विद्या ददाति विनयं, वसुधैव कुटुम्बकं, मातृवत् परदारेषु, अन्ते अस्ति उपरि उक्तं सर्वम् इति। उत्तमचरित्रनिर्माणाय का उक्ति सर्वोत्तमा वर्तते इति प्रश्नः अस्ति। बहुजनाः उपरोक्त सर्वम् इति वदन्ति, किन्तु अत्र विद्या ददाति विनयं विद्यायाः महत्त्वविषये वर्णितः अस्ति। वसुधैव कुटुम्बकं संस्कृतं सांस्कृतिकी भाषा इति वयं वक्तुम् अनेन पारयामः, किन्तु चरित्रविषये कुत्र वर्णितः अस्ति। मातृवत् परदारेषु परद्रव्येषु लोष्टवत्। एतत् सुभाषितं चरित्रनिर्माणाय उत्तमसहयोगी भवति। अतः उत्तमं सम्यक् उत्तरम् अत्र भवति ऑप्शन सी, मातृवत् परदारेषु लोष्टवत् परद्रव्येषु। एतदेव। परवर्ती प्रश्नं प्रति गच्छामः। प्राक् संस्कृतपठनस्य मुख्यं लक्ष्यं किम् आसीत्। अर्थात प्राचीनकाले संस्कृतपठनस्य मुख्यं लक्ष्यं किम् आसीत्। धनोपार्जनं, मोक्षप्राप्ति, पुरुषार्थचतुष्टयम्, उपरोक्तं सर्वं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। पुरातनकाले प्राक्काले संस्कृतपठनस्य किं लक्ष्यम् आसीत्। पुरातनकाले संस्कृतपठनस्य मुख्यं लक्ष्यम् आसीत् पुरुषार्थचतुष्टयम्। पुरुषार्थचतुष्टयम् इत्युक्ते काम, अर्थ, मोक्ष, धर्मः। धर्म अर्थात् सः धार्मिकः भवेत्, सः अन्ते तस्य मोक्षप्राप्तिः भवेत्। एतदेव लक्ष्यमासीत्। अर्थात् संस्कृतपठनस्य मुख्यं लक्ष्यं पुरातनकाले आसीत् पुरुषार्थचतुष्टयं, यत्र वयं वक्तुं शक्नुमः धर्म, अर्थ, काम, मोक्ष। अग्रे गच्छामः। परवर्ती प्रश्नः अस्ति डेस् मुख्यं साधनं भाषा। भावग्रहणे, विषयग्रहणे, भाव अभिव्यक्तेः किमपि न। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। डेस् मुख्यसाधनं भाषा भवति। भावानाम् अभिव्यक्तेः मुख्यसाधनं भाषा भवति। भावग्रहणे कदाचित् भाषा आवश्यकी न भवति अथवा विषयग्रहणे, किन्तु भाव अभिव्यक्तिनिमित्तं यदि वयम् अस्माकं भावं यदि प्रकाशयितुम् इच्छामः तदा अस्माकं किम् आवश्यकं। भाषा निश्चितरूपेण आवश्यकमेव भवति। भावग्रहणे कश्चन शुष्कवृक्षः अस्ति, शुष्कवृक्षं दृष्ट्वा वयं बहु किमपि अध्ययनं कर्तुं शक्नुमः, बहु किमपि वयं जानीमः, किन्तु तत्र भाषायाः आवश्यकता न भवति। किन्तु अभिव्यक्ति यदा वयं कुर्मः, शुष्कवृक्षस्य विषये यदा वयं वदामः, तस्मिन् काले भाषायाः आवश्यकता निश्चयेन भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। सर्वासां भारतीयभाषाणां जननी का। अत्यन्तं सरलः प्रश्नः एव अस्ति। उत्तरमपि अहम् अत्र न वदामि। अत्यन्तं बहुवारमपि परीक्षासु अपि प्रश्नः अपि आगच्छति।
परवर्ती प्रश्नं प्रति गच्छामः। व्यक्तित्वविकासाय भाषा सहायकी भवति। भवति भवान् भवति कियत् समर्थनं करोति, अर्थात व्यक्तित्वस्य विकासाय भाषा सहायकी अस्ति। एतद् उक्तिम् अथवा एतद् वाक्यं भवान् कियत् समर्थनं करोति। पूर्णसहमतं, सामान्यम्, असहमतः वक्तुं न शक्नोमि। अत्र सम्यक् उत्तरमस्ति पूर्णसहमतम् इति। व्यक्तित्वस्य विकासाय भाषा अत्यन्त आवश्यकी भवति एव। येषां व्यक्तित्वं यथा अस्ति तस्य भाषाशैली अपि तथा अस्ति, वयं द्रष्टुं पारयामः एव। परवर्ती प्रश्नः अस्ति, ध्वन्यात्मकशब्दै विचाराणां प्रकटीकरणम् एव भाषा कस्य उक्ति वर्तते। ध्वन्यात्मकशब्दै विचाराणां प्रकटीकरणम् एव भाषा इति कस्य उक्ति भवति। आचार्य दण्डी, प्लाटो, चम्स्की, स्वीट् एतेषु कः एव एतद् उक्ति उक्तवान्। एतदुक्ति भवति कश्चन पाश्चात्यः एव स्वीट् महोदयस्य एव एतदेव उक्ति भवति, ध्वन्यात्मकशब्दै विचाराणां प्रकटीकरणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतभाषा सङ्गणकाय उपयुक्ता भाषा इति केन उक्तं। लॉर्ड मेकाल्, रिक् ब्रिग्स्, तदनु जॉर्ज डाल्टन्, अन्ये अन्ते अस्ति कोऽपि न। संस्कृतं सङ्गणकाय उत्तमा भाषा इति कस्य उक्ति वर्तते। रिक् ब्रिग्स् महोदयस्य एव एतद् उक्ति वर्तते। 1987 तमे वर्षे एव रिक् ब्रिग्स् महोदयः अमेरिका प्रदेशे एकस्यां पत्रिकायां लिखति एव संस्कृतम् एका वैज्ञानिकी भाषा अस्ति, द्वितीय एषा सङ्गणकाय उत्तमा भाषा वर्तते इति। परवर्ती प्रश्नं प्रति गच्छामः। कः ऋग्वेदस्य अनुवादम् आङ्ग्लभाषायां कृतवान्। मार्क्स् मुलर् महोदयेन, विल्सन् चर्चिल् महोदयेन, परवर्ती समये चार्ल्स् विल्सन् महोदयः, कोऽपि न। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति एव। मार्क्स् मुलर् महोदय एव ऋग्वेदस्य अनुवादम् एव 1857 तमे वर्षे एव करोति। अतः सः प्रारम्भिकसमये एव ऋग्वेदस्य अनुवादकारः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं पश्यामः। भारतस्य प्रतिष्ठेत्वे संस्कृतं संस्कृति तथा इति केन उक्तम्। आचार्य दण्डी, प्लाटो, चम्स्की, विल्सन्। अत्र सम्यक् उत्तरं भवति विल्सन् महोदय एव वदति भारतस्य प्रतिष्ठेत्वे संस्कृतं संस्कृति तथा इति, तस्य एव उक्तिः भवति। अर्थात् यदि भारतस्य प्रतिष्ठा यदि इदानीं यदि समाजे अस्ति तस्य मुख्यकारणं भवति भारतस्य संस्कृति। भारतस्य संस्कृति कस्य आधारितं भवति, अर्थात् संस्कृत आधारितम् अस्ति। अतः भारतस्य यदि प्रतिष्ठां विषये यदि वयं चर्चां कुर्मः तत्र वयं वक्तुं शक्नुमः संस्कृतं संस्कृति एतद्द्वयमेव भारतस्य प्रतिष्ठाक्षेत्रे सम्पूर्णसहायतां कुर्वन्ति इति। एते एव केचन अद्यतन प्रश्नाः आसन्। पुनः कश्चन अत्यन्तं महत्त्वपूर्णः भागः अपि आसीत्। आशा करोमि भवन्तः अपि सकुशलम् एतत् सर्वम् अध्ययनं कृतवन्तः। यदि कस्यचित् कुत्रचित् संशयः भवति तर्हि कियत् क्षणात् परं समूहे अहं गूगल् मीट् लिङ्क् प्रेषयामि, तत्रैव समागत्य अस्मिन् विषये चर्चां कर्तुं शक्नुमः। केवलं येषां संशयः भवति ते एव आगच्छन्तु, अन्ये मास्तु एव। अस्तु मित्राणि, धन्यवादः। पुनः मिलामः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।